एक निष्कळमचल संसक्तद्वादशान्तमतिशान्तम् ज्योतिर्विज्ञानमयं परात्परं पावनं शिवं वन्दे। द्वेधा शक्त्या युक्तं पुरुष प्रकृति प्रकार भेदेन अग्निशोमात्मानं जगत्प्रसूतिं महेश्वरं वन्दे। मूर्तित्रयानुषक्तं ब्रह्मा विष्णुर्महेश्वरश्चेति सृष्टिस्थितिलयहेतुं त्रिगुणात्मानं त्रिलोचनं वन्दे। वेदचतुष्टय वेद्यं चतुराश्रम वर्णधर्मकर्तारं चतुरष्टार्धावासं चतुर्भुजं चन्द्रशेखरं वन्दे। पञ्चमहाभूतमयं पञ्चेन्द्रियशक्तिविषयगुणनिलयं पञ्चविभक्तात्मानं पञ्चमुखं पार्वतीपतिं वन्दे। षड्वर्गदुर्गदूरं षट्तर्कवितर्कनिश्चयालक्ष्यं षट्कर्माङ्गसुनिष्ठं षण्मुखजनकं जगद्गुरुं वन्दे। सप्तविकाराव्यक्तं सप्ताधिकसप्तविष्टपाधारं सप्ताश्विकोटिभासं सप्तावलयं पिनाकिनं वन्दे। मूर्त्यष्टकोपपन्नं नागाष्टकभूषणं महादेवम् अष्टमलोकेशानां कस्सभष्टकार्चितं वन्दे। नवशक्तिकृताधारं नवविकसितकाशकुसुमसङ्काशं नवयौवनोपपत्रं नवग्रहाराधितं हरं वन्दे। दशमुखनतचरणयुगं दशमुखहव्यहोम सम्प्रीतिं दशमुखमण्डननमितं दशप्रहारोज्ज्वलं हरं वन्दे। एकादश प्रभेदं रुद्रं शतधा सहस्रधा भूयः सङ्ख्यातीतं मूर्त्यां मायामयमच्युतं मृडं वन्दे। द्वादश सङ्ख्यातीतं माहात्म्यं सर्वभूतरमणीयं निष्कळचिन्तेशानं सर्वेशं पापनाशनं वन्दे। गर्धितशूलकपालं भसितसिताङ्गं त्रिलोचनं जटिलं भीषणपितृवननिलयं नीलग्रीवं दिगम्बरं वन्दे। उग्रं वीरयुतं महान्वितमथो विष्णुं ज्वलन्तान्वितं सम्प्रोक्ताथ च सर्वतो मुखनृसिंहार्णांस्तथा भीषणम्। भद्रं मृत्युयुतं च मृत्युमपि च प्रोक्ता नमाम्यायुतं भूयोऽहं पदमुद्धरेन्मनुमिमां मन्त्रे समस्तार्थदाम्। द्वेधा शक्त्या युक्तं पुरुष प्रकृति प्रकार भेदेन अग्निशोमात्मानं जगत्प्रसूतिं महेश्वरं वन्दे।